श्रीगुरुभ्यो नमः। हरि ओं श्री गणेशाय नमः। श्रीमात्रे नमः। ओं ईशत्रयै नमः। श्रीमद्देवी भागवत महापुराण मूल पारायणம் ஸ்கந்தம் 5 அத்தியாயம் 25. காளியின் கோர யுத்தம். காளி யுத்தம் செய்து தூம்ரலோச்சனன் என்னும் அசுரனை கொன்றது. இது ஸ்ரீ சண்டி எனப்படும் ஸ்ரீமத் தேவி மகாத்மியத்தின் 6வது அத்தியாயத்துடன் ஒப்ப நோக்கத்தக்கது. ஓம் நம चण्डिकायै व्यासोवाच इत्युक्त्वा वीररामासौ वचनं धूम्रलोचनः प्रत्युवाच तदा काली बृहस्य ललितं वचः विदूषकोऽसि जाल्मत्वं शैलोषैव भाषसे वृथा मनोरथां चित्ते करोषि मधुरं वदन् बलवान् बलसंयुक्तः प्रेषितोऽसि दुरात्मना गुरुयुद्धं वृथावादं मुञ्चमूटमते अतुना हत्वा शुम्भं निशुम्भं च त्वदान्यान् वा बलादिकान् देवी क्रुद्धा शराघातैः व्रजयिष्यति निजालयम्. क्वासौ मन्दमति शुम्भः क्व वा विश्वमोद्मोहिनी अयुक्त खलु संसारे विवाह विधिरेतयोः सिंही किं त्वति कामार्ता जम्बुकं कुरुते पतिं करीणि गर्दभं वापि कवयं सुरभिः किमु गच्छ शुम्भं निशुम्भं च वद सत्यं वचो मम कुरु युद्धं न चेत्याहि पातालं तरसाधुना. व्यासोवाच कालिकाया वच श्रुत्वा स दैत्यो धूम्रलोचनः तामुवाच महाभाग क्रोध संरक्तलोचनः दुर्दर्शे त्वां निहत्याजौ सिंहं च मदगर्वितं गृहीत्वैनां कमिष्यामि राजानां प्रत्यहं किल रसभङ्गे भयात् काले बिभेमि त्विह साम्प्रतं. कालिकौवाच किं विकत्तसि मन्दात्मन्नायं धर्मो धनुष्मतां स्वशक्त्या मुञ्च विशिखान् गन्धासि यमसंसदि. व्यासोवाच तच्छ्रुत्वा वचनं दैत्यः संगृह्य कार्मुकं दृढं कालिकां तां शरासारैः ववर्षादिशिलाशितैः देवस्तु प्रेक्षकास्तत्र विमानवरसंस्थिताः तां सुवन्तो जयेद्यूचुः देवीं शक्रपुरोगमाः तयोः परस्परं युद्धं प्रवृत्तं च अतिदारुणं बाणखड्गगदाशक्तिः मुसलादिवृत्कटं कालिका बाणपातैस्तु हत्वा पूर्वं करानत बभञ्जर तत्र तं व्यूढं जहास च मुहुर्मुहुः सापि चिच्छेद तरसा तस्य बाणान् संगतान् मोमोचान् यानुग्रवेगान् दानवोपरि कालिका दैर्बाणै निहतास्तस्य पार्ष्णिग्राहा सहस्रशः बभञ्च च रथं वेगात् सुतं हत्वा करानपि चिच्छेद तत्तनुसद्यो बाणैरुरगसन्निभैः मुतं चक्रे सुराणां सा शङ्खनादं तथा करोत् विरतपरिगं गृह्य सर्वलोहमयं दृढम् आजगामरतोपस्थं कुपितो धूम्रलोचनः वाचा निर्भत्सयन् कालीं करालकालसन्निभः अद्यैव त्वां हनिष्यामि कुरूपे पिङ्गलोचने इत्युक्त्वा सहसागत्य परिगं क्षिपति यदा दृष्ट्वा भस्मीकृतं दैत्यं सैनिका भयविह्वलाः चक्रुपलायनं सद्यो हातातेत्यब्रुवन् पति देवात्तं निहतं दृष्ट्वा दानवं धूम्रलोचनं मुमुचु पुष्पवृष्टिं ते मुदिता गगने स्थिताः रणभूमि तदा राजन् दारुणा समपद्यत निहतै दानवैरैश्वैः करैश्च वारणैस्तथा गृध्रा काकावटाशेन वरभा जम्बुका तथा नानृतुचक्रुषु प्रेतान् पतितान् रणभूमिषु अम्बिका तत्राणस्थानं त्यक्त्वा दूरं तलान्तरे गत्वा चकार चाभ्युग्रं शङ्खनादं भयप्रदं तं दृष्ट्वा दूरशब्दं तु शुम्भसत् छिन्नपादकराक्षांश्च मञ्चकारोपिदानपि मग्नपृष्ठकरिग्रीवान् क्रन्दमानाननेकशः वीक्ष्य शुम्भो निशुम्भश्च क्व गतो धूम्रलोचनः कथं भग्ना समायाता नानीता किं वरानना सैन्यं कुत्र गतं मन्दाः कथयन्तु यथोचितं कस्यायं शङ्खनादो
सद्यः श्रूयते भयवर्धनः गणौचुः फलञ्च पतितं सर्वं निगतो धूम्रलोचनः कृतं कालिकया कर्म रणभूमावमानुषं रङ्गनादोऽम्बिकायास्तु गगनं व्याप्य राजते हर्षतसुरसङ्गानां दानवानां च युशोककृत् यदा निपातिता सर्वे तेन गगनस्तासुराश्चक्रुः पुष्पवृष्टिमुदान्विताः दृष्ट्वा भग्नं बलं सर्वं पतितं धूम्रलोचनं निश्चयस्तु कृतोऽस्माभिः जयो नैव भवेदिति विचारं कुरु राजेन्द्र मन्त्रिभिर्मन्त्रवित्तमैः विस्मयोऽयं महाराज यदेका जगदम्बिका भवद्भिः सह युद्धाय संस्थिता सैन्यवर्जितरा निर्भयैकाकिनी बाला सिंहारूढा मदोत्कटा चित्रमेतान् महाराज भासेतेऽद्भुतमञ्जसा सन्धिर्वा विग्रहो वाद्यस्थानं निर्याणमेव च मन्त्रयित्वा महाराज कुरु कार्यं यथा रुचि तन्सन्निधौ फलं नास्ति तथापि शत्रु समये तत्समीपस्थौ ज्ञातौ च हरिशङ्करौ लोकपाला समीपेद्य वर्धन्ते गगने स्थिताः रक्षो गणाश्च गन्धर्वाः किन्नरा मानुषास्तथा तत्सहायाश्च मन्दव्याः समये सुरतापनः अस्माकम् अतिमानेन ज्ञायते सर्वते दृशम्बिकाया सहायाशा तत्कार्याशा न काचन एका नाशयितुं शक्ता जगत् सर्वं चराचरं का कथा दानवानां तु सर्वेषामिति निश्चयः इति ज्ञात्वा महाभाग यथा रुचि तथा कुरुहितं सत्यम् इदं वाक्यं वक्तव्यम् अनुयायिभिः व्यासोवाच तच्छ्रुत्वा वचनं तेषां शुम्भः परबलार्दनः भ्रातःकालिक कयाध्यैव निहतो धूम्रलोचनः बलञ्च शातितं सर्वं गणाभग्ना समागताः अम्बिकाशङ्खनादं वै करोति मतगर्विता ज्ञानिनां चैव दुर्ज्ञेया गतिकालस्य सर्वथा तृणं वज्रायते नूनं वज्रं चैव तृणायते बलवान् बलहीनः ह्यातैवस्य कतिरीदृशी पृच्छामि त्वां महाभाग किं कर्तव्यमितः परम् अभोग्या चाम्बिका नूनं कारणात् तत्र सागता युक्तं पलायनं वीरयुद्धं वा वद सत्वरं लघुं ज्येष्ठं विजानामि त्वामहं कार्यसङ्कटे निशुम्भोवाच न वा पलायनं युक्तं न दुर्गग्रहणं तथा युद्धमेव परं श्रेयः ससैन्योऽहं गमिष्यामि रणे तु प्रवराश्रितः त्वातामागमिष्यामि तरसा त्वबलामिमाम् अथवा बलवदैवादन्यथा चेद् भविष्यति मृते मयि त्वया कार्यं विमृश्य च पुनः पुनः इति तस्य वच श्रुत्वा शुम्भ प्रोवाच चानुजम् तिष्ठत्वं चण्डमुण्डौ द्वौ गच्छेतां फलसंयुतौ शशकग्रहणायात्र न युक्तं गजमोचनं चण्डमुण्डौ महावीरौ तां हन्तुं सर्वथा क्षमौ इत्युक्त्वा भ्रातरं शुम्भः सम्भाष्य च महाबलौ उवाच वचनं राजा चण्डमुण्डौ पुरस्थितौ गच्छतं चण्डमुण्डौ द्वौ स्वसैन्यपरिवारितौ हन्तुं तामबलां शीघ्रं निर्लज्जां मदगर्विताम् गृहीत्वा तनिहत्याजौ कालिकां पिङ्गलोचनाम् आगम्यतां महाभागौ कृत्वा कार्यं महत्तरं सा नायाति गृहीतापि गर्विता च अम्बिका यदि तथा बाणैः महातीक्ष्णैः हन्तव्याहवमण्डिता इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां पञ्चमस्कन्धे देव्या सह युद्धाय चण्डमुण्डप्रेषणं नाम पञ्चविंशोऽध्यायः। ओम श्री जगदम्बार्पणमस्तु।